ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान्
शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च
नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः
महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे
विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये
विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः
ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये
सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु
ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान्
शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च
नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः
महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे
विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये
विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः
ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु ऋष्यशृङ्गाय मुनये विभाण्टकसुताय च नमः शान्ताधिपतये सद्यसद्वृष्टिहेतवे विभाण्टकसुतः श्रीमान् शान्तापतिरकल्मषः ऋष्यशृङ्ग इति ख्यातः महावर्षं प्रयच्छतु